स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहं पार्थप्रीत्यै पुनरपि मनाक आस्थितो अस्ति पुर्या शक्रप्रस्थं पुरमपि विभो संविधायागतो भूः भद्रां भवदवरजां कौरवेणार्त्यमानां त्वद्वाचा तामहृतकुहनाम् अस्करी शक्रसूनुः तत्र क्रुद्धं बलम् अनुनयन् प्रत्यगाः तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडन्नपि च यमुनाकूलदृष्टा गृहीत्वा तां कालिन्दीं नगरमगमः काण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देव पैतृष्वसेयीं राज्ञा मध्ये सपदि जौरुषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजित् नन्दनां तां बद्ध्वा सप्तापि च वृषपरान् सप्तमूर्तिः निमेषात् भद्रां नाम प्रददुरतते देव सन्तर्दनाद्याः तत्सोदर्या वरद भवतः सापि पैतृष्वसेयी पार्थाद्वैरपि अकृतलवनं तोयमात्राभिलक्ष्यं लक्षं चित्वा शफरमवृथा लक्ष्मणा मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभाः तत्र मध्ये शुश्रोतत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृतायातं पक्षिप्रवरम् अधिरूढः त्वमगमो वहन्नङ्खे भामम् उपवनमिवा रातिभवनं विबिन्दन् दुर्गाणि त्रुटितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकुरुताः शोणितपुरम् मुरस्त्वां पञ्चास्यो जलधिवनमध्यात् उदपतत् सचक्रे चक्रेण प्रदलितशिरा मंक्षुभवता चतुर्दन्तैदन्तावलपतिभिः इन्दानसमरं रथां केन चित्वा नरकमकरोः तीर्णनरकं तुथो भूम्या राज्यं सपदि भगदत्ते अस्य तनये गजं चैकं दत्त्वा प्रजिगयिथ नागा निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलं भौमापाहृतकुण्डलं तददितेः दातुं प्रयातो दिवं शक्रादेः महितः समं दयितया द्युस्त्रीषु दत्तह्रिया ऋत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रम् अभ्यागमः तत्तु श्रीमददोष ईदृश इति वाक्यातुमेवाकृता कल्पद्रुं सत्यभामा भवनभुवि सृजन्
दुश्चसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुः लालयन् केलिभेदैः आश्चर्यात् नारदलोकित विविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश तनयान् पाहि वातालयेश नारायण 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 श्रीकृष्णार्पणमस्तु।